मैत्रेय उवाच प्रजापतेर्दुहितरं शिंशुमारस्य वै ध्रुवः उपयेमे भ्रमिन्नाम तत्सुतौ कल्पवत्सरौ इलायामपि भार्यायां वायोः पुत्र्यां महाबलः पुत्रमुत्कलनामानं योगेश्वरमजीजनत् तमस्त्वकृतोद्वाहो मृगयायां बलीयसा हतः पुण्यजनेनाद्रौ तन्माता तद्गतिं गता ध्रुवो भ्रातृवधं श्रुत्वा कोपामर्षशुचार्पितः जैत्रं स्यन्दनमास्थाय गतः पुण्यजनालयम् गत्वोदीचीन्दिशं राजा रुद्रानुचरसेविताम् ददर्श हिमवद्रोण्यां पुरीं गुह्यकसङ्कुलाम् दद्मौ शङ्खं महाबाहुः खन्दिशश्चानुनादयन् येनोद्विग्नदृशः क्षत्तरुपदेव्योऽत्र सन्भृशम् ततो निष्क्रम्य बलिन उपदेव महाभटाः असहन्तस्तन्निनादमभिपेतुरुदायुधाः सतानापततो वीर उग्रधन्वा महारथः एकैकं युगपत्सर्वानहन् बाणैस्त्रिभिस्त्रिभिः ते वै ललाटलग्नैस्तैरिषुभिः सर्व एव हि मत्वा निरस्तमात्मानमाशंसन् कर्म तस्य तत् तेऽपि चामुममृष्यन्तः पादस्पर्शमिवोरगाः शरैरविध्यन् युगपद्विगुणं प्रचिकीर्षवः ततः परिघनिस्त्रिंशैः प्रासशूलपरश्वधैः शक्तृष्टिभिर्भुषुण्डीभिश्चित्रवाजैः शरैरपि अभ्यवर्षन् प्रकुपिताः सरथं सहसारथिम् इच्छन्तस्तत्प्रतीकर्तुमयुतानां त्रयोदश औत्तानपादिः स तदा शस्त्रवर्षेण भूयसा नोपादृश्यत सञ्छन्न आसारेण यथा गिरिः हाहाकारस्तदैवासीत् सिद्धानां दिवि पश्यताम् हतोऽयं मानवः सूर्यो मग्नः पुण्यजनार्णवे न दत्सु यातु धानेषु जयकाशिष्वथो मृधे उदतिष्ठद्रथस्तस्मान्नीहारादिव भास्करः धनुर्विस्फूर्जयन्नुग्रन् द्विषताङ्खेदमुद्वहन् अस्त्रौघं व्यधमद्बाणैर्घनानीकमिवानिलः तस्य ते चापनिर्मुक्ता भित्त्वा वर्माणि रक्षसाम् कायानाविविशुस्तिग्मा गिरीनशनयो यथा भल्लैः सञ्छिद्यमानानां शिरोभिश्चारुकुण्डलैः ऊरुभिर्हेमतालाभैर्दोर्भिर्वलयवल्गुभिः हारकेयूरमुकुटैरुष्णीषैश्च महाधनैः आस्तृतास्तारणभुवोरेजुर्वीरमनोहराः हतावशिष्टा इतरे रणाजिराद्रक्षो गणाः क्षत्रियवर्यसायकैः प्रायो विकृन्तावयवा विदुद्रुवुर्मृगेन्द्रविक्रीडितयूथपा इव अपश्यमानः स तदा ततायिनं महामृधे कञ्चन मानवोत्तमः पुरीं दिदृक्षन्नपि नाविशद्विषान्नमायिनां वेदचिकीर्षितं जनः इति ब्रुवंश्चित्ररथः स्वसारथिं यत्तः परेषां प्रतियोगशङ्कितः शुश्रावशब्दं जलधेरिवेरितन्नभस्वता दिक्षु रजोऽन्वदृश्यत क्षणेनाच्छादितं व्योमघनानीकेन सर्वतः विस्फुरत्तडिता दिक्षु त्रासयं स्तनयित्नुना ववृषूरुधिरौघास्थिपूय विण्मूत्ररेतसः निपेतुर्गगनादस्य कबन्धान्यग्रतो नघ ततः खे दृश्यत गिरेर्निपेतुः सर्वतो दिशम् गदापरिघनिस्त्रिंशमुसला अश्मवर्षिणः अहयोशनि निःश्वासा वमन्तोऽग्निं मृषाक्षिभिः अभ्यधावन् गजामत्ताः सिंहव्याघ्राश्च यूथशः समुद्र ऊर्मिभिर्भीमः प्लावयन् सर्वतो भुवम् आससादमहाह्रादः कल्पान्त इव भीषणः एवं विधान्यनेकानि त्रासनान्यमनस्विनाम्
ससृजुस्तिग्मगतय आसुर्या माययासुराः ध्रुवे प्रयुक्तामसुरैस्तां मायामतिदुस्तराम् निशाम्य तस्य मुनयः समाशंसन् समागताः मुनय ऊचुः अत्तानपादे भगवांस्तव शार्गधन्वा देवः क्षिणोत्ववनतार्तिहरो विपक्षान् यन्नामधेयमभिधाय निशम्य चाद्धालोकोऽञ्जसा तरति दुस्तरमङ्गमृत्युम् मैत्रेय उवाच निशम्य वदतामेवं वृषीणान् धनुषि ध्रुवः सन्दधेऽस्त्रमुपस्पृश्य यन्नारायणनिर्मितम् सन्धीयमान एतस्मिन् माया गुह्यकनिर्मिताः क्षिप्रं विनेशुर्विदुरक्लेशा ज्ञानोदये यथा तस्यार्शास्त्रं धनुषि प्रयुञ्जतः सुवर्णपुङ्खाः कलहंसवाससः विनिसृता आविविशुर्द्विषद्बलं वनं यथा भीमरवाः शिखण्डिनः तैस्तिग्मधारैः प्रधने शिलीमुखैरितस्ततः पुण्यजना उपद्रुताः तमभ्यधावन् कुपिता उदायुधाः सुपर्णमुन्नद्धफणा इवाहयः सतान् पृषत्कैरभिधावतो मृधे निकृत्तबाहूरुषिरोधरोदरान् निनायलोकं परमर्कमण्डलं व्रजन्ति निर्भिद्य यमूर्ध्वरेतसः तान् हन्यमानानभिवीक्ष्य गुह्यकाननागसश्चित्ररथेन भूरिशः औत्तानपादिं कृपया पितामहो मनुर्जगादोपगतः सहर्षिभिः मनुरुवाच अलं वत्सातिरोषेण तमोद्वारेण पाप्मना येन पुण्यजनानेतानवधिस्त्वमनागसः नास्मत्कुलोचितं तातकर्मैतत्सद्विगर्हितं वधोऽयमुपदेवानामारब्धस्ते कृतैनसाम् नन्वेकस्यापराधेन तत्सङ्गाद्बहवो हताः भ्रातुर्वधाभितप्तेन त्वयाङ्गभ्रातृवत्सल नायं मार्गो हि साधूनां हृषीकेशानुवर्तिनां यदात्मानमसङ्गृह्य पशुवद्भूतवैशसम् सर्वभूतात्मभावेन भूतावासं हरिं भवान् आराध्यापदुराराध्यं विष्णोस्तत्परमं पदम् सत्वं हरेरनुध्यातस्तत्पुंसामपि सम्मतः कथं त्ववद्यं कृतवाननुशिक्षन् सतां व्रतम् तितिक्षया करुणया मैत्र्या चाखिलजन्तुषु समत्वेन च सर्वात्मा भगवान् सम्प्रसीदति सम्प्रसन्ने भगवति पुरुषः प्राकृतैर्गुणैः विमुक्तो जीवनिर्मुक्तो ब्रह्मनिर्वाणमृच्छति भूतैः पञ्चभिरारब्धो योषित्पुरुष एव हि तयोर्व्यवायात् सम्भूतिर्योषित्पुरुषयोरिह एवं प्रवर्तते सर्गस्थितिः प्रलय एव च गुणव्यतिकराद्राजन्मायया परमात्मनः निमित्तमात्रं तत्रात्मा निर्गुणः पुरुषर्षभः व्यक्ताव्यक्तमिदं विश्वं यत्र भ्रमति लोहवत् सखल्विदं भगवान् योगशक्त्या गुणप्रवाहेषु विभक्तवीर्यः करोत्यकर्तेव निहन्त्यहन्ता चेष्टा विभूम्नः खलु दुर्विभाव्या सोऽनन्तोऽन्तकरः कालो नादिरादिकृदव्ययः जनञ्जनेन जनयन्मारयन् मृत्युनात्मनः न वै स्वपक्षोऽस्य विपक्ष एव वा परस्य मृत्योर्विशतः समं प्रजाः धावमानमनुधावन्त्यनीशा यथा रजांस्यनिलं भूतसङ्घाः आयुषोपचयन् जन्तोस्तथैवोपचयं विभुः उभाभ्यां रहितः स्वस्थो दुःस्थस्य विदधात्यसौ केचित् कर्म वदन्त्येनं स्वभावमपरे नृप एके कालं परे दैवं पुंसः काममुतापरे अव्यक्तस्याप्रमेयस्य नानाशक्त्युदयस्य च न वै चिकीर्षितं तातको वेदाद्धास्य सम्भवम् नैवैते पुत्रकभ्रातुर्हन्तारो धनदानुगाः
विसर्गादानयोस्तात पुंसो दैवं हि कारणम् स एव विश्वं सृजति स एवावतिहन्ति च अथापि ह्यनहङ्कारान्नाज्यते गुणकर्मभिः एष भूतानि भूतात्मा भूतेशो भूतभावनः स्वशक्त्या मायया युक्तः सृजत्यत्ति च पाति च तमेव मृत्युममृतं तात दैवं सर्वात्मनोपैहि जगत्परायणम् यस्मै बलिं विश्वसृजो हरन्ति गावो यथा वै नसि दामयन्त्रिताः यः पञ्चवर्षो जननीं त्वं विहाय मातुः सपत्न्या वचसा भिन्नवर्मा वनं गतस्तपसा प्रत्यगक्षमाराध्य लेभे मूर्ध्निपदं त्रिलोक्याः तमेव मङ्गात्मनि मुक्तविग्रहैर्व्यपाश्रितं निर्गुणमेकमक्षरम् आत्मानमन्विष्य विमुक्तिमात्मदृग्यस्मिन्निदं भिन्नमसत्प्रतीयते त्वं प्रत्यगात्मनि सदा भगवत्यनन्त आनन्दमात्र उपपन्नसमस्तशक्तौ भक्तिं विधाय परमां शनकैरविद्याग्रन्थिं विभेत्स्यसि ममाहमिति प्ररूढाम् सम्यच्छरोषं भद्रन्ते प्रतीपं श्रेयसां परम् श्रुतेन भूयसा राजन्नगदेन यथामयम् येनोपसृष्टात् पुरुषाल्लोक उद्विजते भृशम् न बुधस्तद्वशं गच्छेदिच्छन्न भयमात्मनः हेलनं गिरिशभ्रातुर्धनदस्य त्वया कृतम् यज्जघ्निवान् पुण्यजनान् भ्रातृघ्नानित्यमर्षितः तं प्रसादय वत्साशु सन्नत्या प्रश्रयोक्तिभिः न यावन्महतां तेजः कुलन्नाभिभविष्यति इत्युक्तस्तं प्रणम्याह भगवंस्तेऽनुशासनम् आतिष्ठे भ्रातृमात्रोर्मे शोचतः क्षम्यतामिति मैत्रेय उवाच एवं स्वायम्भुवः पौत्रमनुशास्य मनुर्ध्रुवम् तेनाभिवन्दितः साकं ऋषिभिः स्वपुरं ययौ मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्यवैशसादपेतमन्युर्भगवान् धनेश्वरः तत्रागतश्चारणयक्षकिन्नरैः संस्तूयमानोऽभ्यवदत्कृताञ्जलिम् धनद उवाच भो भो क्षत्रियदायादपरितुष्टोऽस्मि तेन घ यस्त्वं पितामहादेशाद्वैरं दुस्त्यजमत्यजः न भवानवधीद् यक्षान्न यक्षा भ्रातरं तव काल एव हि भूतानां प्रभुरप्ययभावयोः अहं त्वमित्यपार्थाधीरज्ञानात् पुरुषस्य हि स्वाप्नीव भात्यनुध्यानाद्यथा बन्धविपर्ययः तद्गच्छध्रुवभद्रन्ते भगवन्तमधोक्षजम् सर्वभूतात्मभावेन सर्वभूतात्मविग्रहम् भजस्व भजनीयाङ्घ्रिमभवाय भवच्छिदम् युक्तं विरहितं शक्त्या गुणमय्यात्ममायया गुणीः कामं नृपयन्मनोगतं मत्तस्त्वमौत्तानपदे विशङ्कितः वरार्हणोऽस्यम्बुजनाभपादयोर्निरन्तरं त्वां वयमङ्गशुश्रुमा मैत्रेय उवाच स राजराजेन वराय चोदितो ध्रुवो महाभागवतो महामतिः हरौ सवव्रे चलितां स्मृतिं यया तरत्ययत्नेन दुरत्ययन्तमः तस्य प्रीतेन मनसा तान् दत्वैलिबिलस्ततः पश्यतोऽन्तर्दधे सोऽपि स्वपुरं प्रत्यपद्यत अथाय जतयज्ञेशं क्रतुभिर्भूरि दक्षिणैः द्रव्यक्रिया देवतानां कर्मफलप्रदम् सर्वात्मन्यच्युते सर्वे तीव्रौघां भक्तिमुद्वहन् ददर्शात्मनि भूतेषु तमेवावस्थितं विभुम् तमेव शीलसम्पन्नं ब्रह्मण्यं दीनवत्सलम् गोप्तारं धर्मसेतूनां मेनिरे पितरं प्रजाः षट्त्रिंशद्वर्षसाहस्रं शशासक्षितिमण्डलम् भोगैः पुण्यक्षयं कुर्वन् अभोगैरशुभक्षयम्
एवं बहुसवं कालं महात्मा विकलेन्द्रियः त्रिवर्गौपयिकन्नीत्वा पुत्रायादान्नृपासनम् मन्यमान इदं विश्वं मायारचितमात्मनि अविद्यारचितस्वप्नगन्धर्वनगरोपमम् आत्मस्त्र्यपत्यसुहृदो बलमृद्धकोशमन्तः पुरं परिविहार भुवश्च रम्याः भूमण्डलं जलधिमेखलमाकलय्य कालोपसृष्टमिति स प्रययौ विशालाम् तस्या विशुद्धकरणः शिववार्विगाह्यबद्धासनो जितमरुन्मनसा हृताक्षः स्थूले दधार भगवत्प्रतिरूप एतध्यायंस्तदव्यवहितो व्यसृजत्समाधौ भक्तिं हरौ भगवति प्रवहन्नजस्रमानन्दबाष्पकलया मुहुरर्द्यमानः विक्लिद्यमानहृदयः पुलकाचिताङ्गो नात्मानमस्मरदसाविति मुक्तलिङ्गः स ददर्श विमानाग्र्यन्नभसोऽवतरद्भुवः विभ्राजयद्दशदिशोराकापतिमिवोदितम् तत्रानुदेवप्रवरौ चतुर्भुजौ श्यामौ किशोरावरुणाम्बुजे क्षणौ स्थिताववष्टभ्यगदां सुवाससौ किरीटहाराङ्गदचारुकुण्डलौ विज्ञायता उत्तमभावकिङ्करावभ्युत्थितः साध्वससन्नविक्रमः ननामनामानि गृणन्मधुद्विषः पार्षत्प्रधानाविति संहताञ्जलिः तं कृष्णपादाभिनिविष्टचेतसं बद्धाञ्जलिं प्रश्रयनम्रकन्धरम् सुनन्दनन्दावुपलभ्य संवितं प्रीत्योचतुः पुष्करनाभसम्मतौ सुनन्दनन्दावूचतुः भो भो भद्रसुभद्रन्ते वचो नो वहितः शृणु यः पञ्चवर्षस्तपसा भवान् देवमतीतृपत् तस्याखिलजगद्धातुर्विद्धि देवस्य शार्गिणः पार्षदाविह सम्प्राप्तौ नेतुं त्वां भगवत्पदम् सुदुर्जयं विष्णुपदञ्जितं त्वया यत्सूरयो प्राप्य विचक्षते परम् आतिष्ठतच्चन्द्रदिवाकरादयो ग्रहर्क्षताराः पर्यन्ति दक्षिणम् अनास्थितन्ते पितृभिरन्यैरप्यङ्गकर्हिचित् आतिष्ठजगतां वन्द्यन्तद्विष्णोः परमं पदम् एतद्विमानप्रवरमुत्तमश्लोकमौलिना उपस्थापितमायुष्मन्नधिरोढुं त्वमर्हसि मैत्रेय उवाच निशम्य वैकुण्ठनियोज्य मुख्ययोर्मधुच्युतां वाचमुरुक्रमप्रियः कृताभिषेकः कृतनित्यमङ्गलो मुनीन् प्रणम्याशिषमभ्यवादयत् परीत्याभ्यर्च्य धिष्ण्याग्र्यं पार्षदावभिवन्द्य च इयेष तदधिष्ठातुं बिभ्रद्रूपं हिरण्मयम् तदा दुन्दुभयो नेदुर्मृदङ्गपणवादयः गन्धर्वमुख्याः प्रजगुःपेतुः कुसुमवृष्टयः स च स्वर्लोकमारोक्ष्यन् सुनीतिं जननीं ध्रुवः अन्वस्मरदहं हित्वा नैनां यास्ये त्रिविष्टपम् इति व्यवसितं तस्य व्यवसीयसुरोत्तमौ दर्शयामास तुर्देवीं देवयानेन चाग्रगाम् तत्र तत्र प्रशंसद्भिः पथि वैमानिकैः सुरैः अवकीर्यमाणो ददृशे कुसुमैः क्रमशोग्रहान् त्रिलोकीन् देवयानेन सोऽतिव्रज्य मुनीनपि पुरस्ताद्यध्रुवगतिं विष्णोः पदमथाभ्यगात् यद्भ्राजमानं सरुचैव सर्वतो लोकास्त्रयो ह्यनुविभ्राजन्त एते न ते खलाजन्तुषु ये त्वनुग्रहाद्व्रजन्ति भद्राणि चरन्ति ये निशम् शान्ताः समदृशः शुद्धाः सर्वभूतानुरञ्जनाः यान्त्यञ्जसाच्युतपदमच्युतप्रियबान्धवाः इत्युत्तानपदः पुत्रो ध्रुवः कृष्णपरायणः अभूत्रयाणां लोकानां चूडामणिरिवामलः गम्भीरवेगानिमिषान् ज्योतिषां चक्रमर्पितम् यस्मिन् भ्रमति कौरव्यमेढ्यामिव गवाङ्गणः
महिमानं विलोक्यास्य नारदो भगवान् ऋषिः आतोद्यं वितुदन् श्लोकान् सत्रे गायत्प्रचेतसाम्। नारद उवाच नूनं सुनीतेः पतिदेवतायास्तपः प्रभावस्य सुतस्य तां गतिम् दृष्ट्वाभ्युपायानपि वेदवादिनो नैवाधिगन्तुं प्रभवन्ति किन्नृपाः। यः पञ्चवर्षो गुरुदारवाक्षरैर्भिन्नेन यातो हृदयेन दूयता वनं ममादेशकरोजितं प्रभुञ्जिगाय तद्भक्तिगुणैः पराजितम्। यः क्षत्रबन्धुर्भुवि तस्याधिरूढमन्वारुरुक्षेदपि वर्षपूगैः यः पञ्चवर्षो यदहोभिरल्पैः प्रसाद्य वैकुण्ठमवाप तत्पदम्। मैत्रेय उवाच एतत्ते भिहितं सर्वं यत्पृष्टोऽहमिह त्वया ध्रुवस्योद्दामयशसश्चरितं सम्मतं सताम्। धन्यं यशस्यमायुष्यं पुण्यं स्वस्त्ययनं महत् स्वर्ग्यं ध्रव्यं सौमनस्यं प्रशस्यमघमर्षणम्। श्रुत्वैतच्छ्रद्धया भीक्ष्णमच्युतप्रियचेष्टितम् भवेद्भक्तिर्भगवति यया स्यात् क्लेशसंक्षयः। महत्त्वमिच्छतां तीर्थं श्रोतुशीलादयो गुणाः यत्र तेजस्तदिच्छूनां मानो यत्र मनस्विनाम्। प्रयतः कीर्तयेत् प्रातः समवायेद्विजन्मनाम् सायं च पुण्यश्लोकस्य ध्रुवस्य चरितं महत्। पौर्णमास्यां सिनीवाल्यां द्वादश्यां श्रवणेऽथवा दिनक्षये व्यतीपाते सङ्क्रमेऽर्कदिनेऽपि वा श्रावयेच्छ्रद्दधानानां तीर्थपादपदाश्रयः। नेच्छंस्तत्रात्मनात्मानं सन्तुष्ट इति सिद्ध्यति ज्ञानमज्ञाततत्त्वाय यो दद्यात् सत्पथे मृतम्। कृपालोर्दीननाथस्य देवास्तस्यानुगृह्णते इदं मया ते भिहितं कुरुद्वहध्रुवस्य विख्यातविशुद्धकर्मणः। हित्वार्भकः क्रीडनकानि मातुर्गृहं च विष्णुं शरणं यो जगाम। श्रीशुक उवाच निशम्य कौशारविणोपवर्णितं ध्रुवस्य वैकुण्ठपदाधिरोहणम् प्ररूढभावो भगवत्यधोक्षजे प्रष्टुं पुनस्तं विदुरः प्रचक्रमे। विदुर उवाच केते प्रचेतसो नाम कस्यापत्यानि सुव्रत कस्यान्ववा ये प्रख्याताः कुत्र वा सत्रमासत। मन्ये महाभागवतन्नारदं देवदर्शनम् येन प्रोक्तः क्रियायोगः परिचर्याविधिर्हरेः। स्वधर्मशीलैः पुरुषैर्भगवान् पुरुषोत्तमः युज्यमानो भक्तिमता नारदेनेरितः किल। यास्ता देवर्षिणा तत्र वर्णिता भगवत्कथाः मह्यं शुश्रूषवे ब्रह्मन् कार्त्स्न्येनाचष्टुमर्हसि। मैत्रेय उवाच ध्रुवस्य चोत्कलः पुत्रः पितरिप्रस्थिते वनम् सार्वभौमश्रियन्नैच्छदधिराजासनं पितुः। स जन्मनोपशान्तात्मा निस्सङ्गः समदर्शनः ददर्शलोके विततमात्मानं लोकमात्मनि। आत्मानं ब्रह्मनिर्वाणं प्रत्यस्तमितविग्रहम् अवबोधरसैकात्म्यमानन्दमनुसन्ततम्। अव्यवच्छिन्नयोगाग्निदग्धकर्ममलाशयः स्वरूपमवरुन्धानो नान्यदस्मात्तदैक्षत। जडान्धबधिरोन्मत्तमूकाकृतिरतन्मतिः लक्षितः पथि बालानां प्रशान्तार्चिरिवानलः। मत्वा तञ्जडमुन्मत्तं कुलवृद्धाः समन्त्रिणः वत्सरं भूपतिं चक्रुर्यवीयां सम्भ्रमे सुतम्। स्वर्वीथिर्वत्सरस्येष्टा भार्या सूतषडात्मजान् पुष्पार्णन्तिग्मकेतुं च इषमूर्जं वसुञ्जयम्। पुष्पार्णस्य प्रभा भार्या दोषा च द्वे बभूवतुः प्रातर्मध्यन्दिनं सायमिति ह्यासन् प्रभासुताः।
प्रदोषो निशिथो व्युष्ट इति दोषासुतास्त्रयः व्युष्टः सुतं पुष्करिण्यां सर्वतेजसमादधे स चक्षुः सुतमाकूत्यां पत्न्यां मनुमवापः मनोरसूतमहिषी वैराजानड्वलासुतान् पुरुकुत्सन्त्रितं द्युम्नं सत्यव्रतं मृतव्रतम् अग्निष्टोममतीरात्रं सुद्युम्नं शिबिमुल्मुखम् उल्मुको जनयत्पुत्रान् पुष्करिण्यां षडुत्तमान् अङ्गं सुनासमाख्यातिं क्रतुमाङ्गिरसङ्गयम् सुनीथाङ्गस्य या पत्नी सुषुवेवेनमुल्बणम् यद्दौशील्यात् स राजर्षिर्निर्विण्णो निरगात्पुरात् यमङ्गशेपुः कुपिता वाग्वज्रा मुनयः किल गतासोस्तस्य भूयस्ते ममन्थुर्दक्षिणङ्करम् अराजके तदालोके दस्युभिः पीडिताः प्रजाः जातो नारायणांशेन पृथुः पृथुपराक्रमः विदुर उवाच तस्य शीलनिधेः साधोर्ब्रह्मण्यस्य महात्मनः राज्ञः कथमभूद्दुष्टा प्रजा यद्विमना ययौ किञ्चाम्होवेनमुद्दिश्य ब्रह्मदण्डमयूयुजन् दण्डव्रतधरे राज्ञिमुनयो धर्मकोविदाः नावध्येयः प्रजापालः प्रजाभिरघवानपि यदसौ लोकपालानां बिभर्त्योजस्वतेजसा एतदाख्याहि मे ब्रह्मन् सुनीथात्मजचेष्टितम् श्रद्धधानाय भक्ताय त्वं परावरवित्तमः मैत्रेय उवाच अङ्गोष्वमेधं राजर्षिराजहारमहाक्रतुम् नाजग्मुर्देवतास्तस्मिन्नाहूता ब्रह्मवादिभिः तमूचुर्विस्मितास्तात यजमानमथर्त्विजः हवींषि हूयमानानि न ते गृह्णन्ति देवताः राजन् हवींषदुष्टानि श्रद्धया सादितानि ते छन्दांस्ययातयामानि योजितानि धृतव्रतैः न विदामेह देवानां हेलनं वयमण्वपि यन्न गृह्णन्ति भागान् स्वान्ये देवाः कर्मसाक्षिणः मैत्रेय उवाच अङ्गोद्विजवचः श्रुत्वा यजमानः सुदुर्मनाः तत्प्रष्टुं व्यसृजद्वाचं सदस्यांस्तदनुज्ञया नागच्छन्त्याहुता देवा न गृह्णन्ति ग्रहानिह सदसस्पतयो ब्रूत किमवद्यं मया कृतम् सदस्याऊचुः नरदेवेह भवतो नावद्यं हि मनाक् स्थितम् अस्त्येकं प्राक्तनमघं यदि हे दृक्त्वमप्रजः तथा साधय भद्रन्त आत्मानं सुप्रजन्नृप इष्टस्ते पुत्रकामस्य पुत्रं दास्यति यज्ञभुक् यथा स्वभागधेयानि ग्रहीष्यन्ति दिवौकसः यद्यज्ञपुरुषः साक्षादपत्याय हरिर्वृतः तांस्तान् कामान् हरिर्दद्याद्यान् कामयते जनः आराधितो यथैवैष यथा पुंसां फलोदयः इति व्यवसिता विप्रास्तस्य राज्ञः प्रजातये पुरोडाशन्निरवपन् शिपिविष्टाय विष्णवे तस्मात् पुरुष उत्तस्थौ हेममाल्यमलाम्बरः हिरण्मयेन पात्रेण सिद्धमादाय पायसम् स विप्रानुमतो राजा गृहीत्वाञ्जलिनोदनम् अवघ्राय मुदा युक्तः प्रादात्पत्न्या उदारधीः सा तत्पुंसवनं राज्ञी प्राश्यर्तौ पत्युरादधे ततः काल उपावृत्ते कुमारं सुषुवे प्रजा सबाल एव पुरुषो मातामहमनुव्रतः अधर्मांशोद्भवं मृत्युन्तेनाभवदधार्मिकः सशरासनमुद्यम्य मृगयुर्वनगोचरः हन्त्यसाधुर्मृगान् दीनान् वेनोऽसावित्यरौज्जनः आक्रीडे क्रीडतो बालान् वयस्यानतिदारुणः
प्रसह्य निरनुक्रोशः पशुमारममारयत् तं विलक्ष्य खलं पुत्रं शासनैर्विविधैर्नृपः यदा न शासितुं कल्पो भृशमासीत् सुदुर्मनाः प्रायेणाभ्यर्चितो देवो ये प्रजागृहमेधिनः कदपत्यकृतं दुःखं येन विन्दन्ति दुर्भरम् यतः पापीयसी कीर्तिरधर्मश्च महान् नृणाम् यतो विरोधः सर्वेषां यत आधिरनन्तकः कस्तं प्रजापदेशं वै मोहं बन्धनमात्मनः पण्डितो बहुमन्येत यदर्थाः क्लेशदा गृहाः कदपत्यं वरं मन्ये सदपत्याच्छुचां पदात् निर्विद्येत गृहान्मर्त्यो यत्क्लेशनिवहा गृहाः एवं स निर्विण्णमना नृपो गृहान्निशीथ उत्थाय महोदयोदयात् अलब्धनिद्रोऽनुपलक्षितो नृभिर्हित्वा गतो वेन सुवं प्रसुप्ताम् विज्ञाय निर्विद्यगतं पतिं प्रजाः पुरोहितामात्यसुहृद्गणादयः विचिक्युरुर्व्यामतिशोककातरा यथा निगूढं पुरुषं कुयोगिनः अलक्षयन्तः पदवीं प्रजापतेर्हतोद्यमाः प्रत्युपसृत्य ते पुरीम् ऋषीन् समेतानभिवन्द्य साश्रवोऽन्यवेदयन् पौरवभर्तृविप्लवम् मैत्रेय उवाच भृग्वादयस्ते मुनयो लोकानां क्षेमदर्शिनः गोप्तर्यसति वै नॄणां पश्यन्तः पशुसाम्यताम् वीरमातरमाहूय सुनीतां ब्रह्मवादिनः प्रकृत्या सम्मतं वेनमभ्यषिञ्चन् पतिं भुवः श्रुत्वा नृपासनगतं वेनमत्युग्रशासनम् निलिल्युर्दस्य वः सद्यः सर्पत्रस्ता इवाखवः स आरूढनृपस्थान उन्नद्धोष्टविभूतिभिः अवमेने महाभागान् स्तब्धः सम्भावितः शठः एवं मदान्ध उत्सिक्तो निरङ्कुश इव द्विपः पर्यटन् रथमास्थाय कम्पयन्निव रोदसी न यष्टव्यन्न दातव्यन्न होतव्यं द्विजाः क्वचित् एवन्यवारयद्धर्मं भेरीघोषेण सर्वतः वेनस्यावेक्ष्य मुनयो दुर्वृत्तस्य विचेष्टितम् विमृश्य लोकव्यसनं कृपयोचुः स्म सत्रिणः अहो उभयतः प्राप्तं लोकस्य व्यसनं महत् दारुण्युभयतो दीप्त इव तस्करपालयोः अराजकभयादेशः कृतो राजा तदर्हणः ततोऽप्यासीद्भयं त्वद्य कथं स्यात् स्वस्ति देहिनाम् अहेरिव पयः पोषः पोषकस्याप्यनर्थकृत् वेनः प्रकृत्यैव खलः सुनीथा गर्भसम्भवः निरूपितः प्रजापालः स जिघांसति वै प्रजाः तथापि सान्त्वयामो मुम्मास्मांस्तत्पातकं स्पृशेत् तद्विद्वद्भिरसद्वृत्तो वेनोऽस्माभिः कृतो नृपः सान्त्वितो यदि नो वाचन्न ग्रहीष्यत्यधर्मकृत् लोकधिक्कारसन्दग्धं दहिष्यामः स्वतेजसा एवमध्यवसायैनं मुनयो गूढमन्यवः उपव्रज्याब्रुवन्वेनं सान्त्वयित्वाथ सामभिः नृपवर्यनिबोधैतद्यत्ते विज्ञापयाम भोः आयुःश्रीबलकीर्तीनां तव तात विवर्धनम् धर्माचरितः पुंसां वाङ्मनः कायबुद्धिभिः लोकान् विशोकान् वितरत्यथानन्त्यमसङ्गिनाम् स ते मा विनशेद्वीरप्रजानां क्षेमलक्षणः यस्मिन् विनष्टे नृपतिरैश्वर्यादवरोहति राजन्न साध्वमात्येभ्यश्चोरादिभ्यः प्रजा नृपः रक्षन् यथा बलिं गृह्णन्निह प्रेत्य च मोदते यस्य राष्ट्रे पुरे चैव भगवान् यज्ञपूरुषः इज्यते स्वेन धर्मेण जनैर्वर्णाश्रमात्मकैः तस्य राज्ञो महाराज भगवान् भूतभावनः
परितुष्यति विश्वात्मा तिष्ठतो निजशासने तस्मिंस्तुष्टे किमप्राप्यं जगतामीश्वरेश्वरे लोकाः सपालाः ह्येतस्मै हरन्ति बलिमादृताः तं सर्वलोकामरयज्ञसङ्ग्रहं त्रयीमयं द्रव्यमयं तपोमयम् यज्ञैर्विचित्रैर्यजतो भवायते राजन् स्वदेशाननुरोद्धुमर्हसि यज्ञेन युष्मद्विषये द्विजातिभिर्वितायमानेन सुराः कलाहरेः स्विष्टाः सुतुष्टाः प्रदिशन्ति वाञ्छितं तद्धेलनं नार्हसि वीरचेष्टितुम् वेन उवाच बालिशा बत यूयं वै अधर्मे धर्ममानिनः ये वृत्तिदं पतिं हित्वा जारं पतिमुपासते अवजानन्ति ये मूढा नृपरूपिणमीश्वरम् नानुविन्दन्ति ते भद्रमिह लोके परत्र च को यज्ञपुरुषो नाम यत्र वो भक्तिरीदृशी भर्तृस्नेहविदूराणां यथा जारे कुयोषिताम् विष्णुर्विरिञ्चो गिरिश इन्द्रो वायुर्यमो रविः पर्जन्यो धनदः सोमः क्षितिरग्निरपां पतिः एते चान्ये च विबुधाः प्रभवो वरशापयोः देहे तिष्ठन्ति नृपतेः सर्वदेवमयो नृपः तस्मान्मां कर्मभिर्विप्रायजध्वं गतमत्सराः बलिं च मह्यं हरतमत्तोऽन्यः कोऽग्रभुक् पुमान् मैत्रेय उवाच इत्थं विपर्ययमतिः पापीयानुत्पथं गतः अनुनीयमानस्तद्याज्ञान्न चक्रे भ्रष्टमङ्गलः इति ते सकृतास्तेन द्विजाः पण्डितमानिना भग्नायां हव्ययाज्ञायां तस्मै विदुरचुक्रुधुः हन्यतां हन्यतामेष पापः प्रकृतिदारुणः जीवन् जगदसावाशु कुरुते भस्मसाद्ध्रुवम् नायमर्हत्य सदृत्तो नरदेववरासनम् यो वै यज्ञपतिं विष्णुं विनिन्दत्यनपत्रपः को वैनं परिचक्षीतवेनमेकमृते शुभम् प्राप्त ईदृशमैश्वर्यं यदनुग्रहभाजनम् इत्थं व्यवसिता हन्तु मृषयो रूढमन्यवः निजघ्नुर्हुङ्कृतैर्वेनं हतमच्युतनिन्दया ऋषिभिः स्वाश्रमपदं गते पुत्रकलेवरम् सुनीता पालयामास विद्यायोगेन शोचति एकदा मुनयस्ते तु सरयूसलिलाप्लुताः हुत्वाग्निं सत्कथाश्चक्रुरुपविष्टाः सरित्तटे वीक्ष्योत्थितान् महोत्पातानाहुर्लोकभयङ्करान् अप्यभद्रमनाथायादस्युभ्यो न भवेद्भुवः एवं ब्रुवत्सु ऋषिषु धावतां सर्वतो दिशम् पांसुः समुत्थितो भूमेश्चोराणां वसुलुम्पताम् तदुपद्रवमाज्ञाय लोकस्य वसुलुम्पताम् भर्तर्युपरते तस्मिन्नन्योन्यं च जिघांसताम् चोरप्रायं जनपदं हीनसत्त्वमराजकम् लोकानावारयं छक्ता अपि तद्दोषदर्शिनः ब्राह्मणः समदृक्शान्तो दीनानां समुपेक्षकः स्रवते ब्रह्म तस्यापि भिन्नभाण्डात् पयो यथा नाङ्गस्य वंशो राजर्षेरेष संस्थातुमर्हति अमोघवीर्या हि नृपावंशेऽस्मिन् केशवाश्रयाः विनिश्चित्यैव मृषयो विपन्नस्य महीपतेः ममन्थुरूरुन्तरसा तत्रासीद्बाहुको नरः काककृष्णोऽतिह्रस्वाङ्गो ह्रस्वबाहुर्महाहनुः ह्रस्वपान्निम्ननासाग्रो रक्ताक्षस्ताम्रमूर्धजः तन्तु ते वनतं दृष्ट्वा किं करोमीति वादिनम् निषीदेत्यब्रुवंस्तात स निषादस्ततोऽभवत् तस्य वंश्यास्तु नैषादा गिरिकाननगोचराः योपाहरज्जायमानो वेन कल्मषमुल्बणम्
मैत्रेय उवाच अथ तस्य पुनर्विप्रैर्विपन्नस्य महीपतेः बाहुभ्यां मध्यमानाभ्यां मिथुनं समपद्यत तद्दृष्ट्वा मिथुनं जातमृषयो ब्रह्मवादिनः ऊचुः परमसन्तुष्टा विदित्वा भगवत्कलाम् ऋषय ऊचुः एष विष्णोर्भगवतः कला भुवनपावनी इयं च लक्ष्मीः सम्भूतिः पुरुषस्यानपायिनी प्र ऊचुः अत्र तु प्रथमो राज्ञां पुमान् प्रथयिता यशः पृथुर्नाम महाराजा भविष्यति पृथुश्रवाः इयं च देवी सुदती गुणभूषणभूषणा अर्चिर्नाम वरारोहा पृथुमेवावरुन्धती एष साक्षाद्धरेरंशो जातो लोकरिरक्षया इयं च तत्परा हि श्रीरनुजज्ञेन पायिनी मैत्रेय उवाच प्रशंसन्ति स्म तं विप्रा गन्धर्वप्रमुखा जगुः मुमुचुः सुमनोधाराः सिद्धा नृत्यन्ति तत्स्त्रियः शङ्खतूर्यमृदङ्गाद्या नेदुर्दुन्दुभयो दिवि तत्र सर्व उपाजग्मुर्देवर्षि पितॄणाङ्गणाः ब्रह्मा जगद्गुरुर्देवः सहागत्य सुरेश्वरैः वैन्यस्य दक्षिणे हस्ते दृष्ट्वा चिह्नं गदाभृतः पादयोररविन्दं च तस्मिन् मेने हरेः कलाम् यस्या प्रतिहतं चक्रमंशस्य परमेष्ठिनः तस्याभिषेक आरब्धो ब्राह्मणैर्ब्रह्मवादिभिः आभिषेचनिकान्यस्मै आजह्रुः सर्वतो जनाः सरित्समुद्रागिरयो नागा गावः खगा मृगाः द्यौः क्षितिः सर्वभूतानि समाजह्रुरुपायनम् सोऽभिषिक्तो महाराजः सुवासाः साध्वलङ्कृतः पत्न्यार्चिषालङ्कृतया विरेजेऽग्निरिवापरः तस्मै जहारधनदोहैमं वीरवरासनम् वरुणः सलिलस्रावमातपत्रं शशिप्रभम् वायुश्च वालव्यजने धर्मः कीर्तिमयीं स्रजम् इन्द्रः किरीटमुत्कृष्टं दण्डं संयमनं यमः ब्रह्मा ब्रह्ममयं वर्म भारतीहारमुत्तमम् हरिः सुदर्शनं चक्रं तत्पत्न्यव्याहतां श्रियम् दशचन्द्रमसिं रुद्रः शतचन्द्रं तथाम्बिका सोमो मृतमयानश्वांस्त्वष्टारूपाश्रयं रथम् अग्निराजगवञ्चापं सूर्यो रश्मिमया निशून् भूः पादुके योगमये द्यौः पुष्पबलिमन्वहम् नाट्यं सुगीतं वादित्रमन्तर्धानं च खेचराः ऋषयश्चाशिषः सत्याः समुद्रः शङ्खमात्मजम् सिन्धवः पर्वता नद्यो रथवीथिर्महात्मनः सूतोऽथमागधो बन्दी संस्तोतुमुपतस्थिरे स्तावकां स्थानभिप्रेत्य पृथुर्वैन्यः प्रतापवान् मेघनिर्ह्रादया वाचा प्रहसन्निदमब्रवीत् पृथुर्वाच हे सूत हे मागधसौम्यबन्दिन् लोकेऽधुना स्पष्टगुणस्य मे स्यात् किमाश्रयो मेस्तव एष योज्यतां मामय्यभूवन् वितथा गिरो वः तस्मात् परोक्षे स्मदुपाश्रितान्यलङ्करिष्यथ स्तोत्रमपीड्यवाचः सत्युत्तमश्लोकगुणानुवादे जुगुप्सितन्नस्तवयन्ति सभ्याः महद्गुणानात्मनि कर्तुमिच्छन् कस्तावकैस्तावयते सतोऽपि स वै भविष्यन्निति विप्रलब्धो जनापहासं कुमतिर्न वेद प्रभवो ह्यात्मनस्तोत्रं जुगुप्सन्त्यपि विश्रुताः ह्रीमन्तः परमोदाराः पौरुषं वा विगर्हितम् वयं त्वविदिता लोके सूताद्यापि वरीमभिः कर्मभिः कथमात्मानं गापयिष्याम बालवत् मैत्रेय उवाच इति ब्रुवाणन् नृपतिं गायका मुनिचोदिताः
तुष्टुवुस्तुष्टमनसस्तद्वागमृतसेवया। सूतावूचुः नालं वयन्ते महिमानुवर्णने यो देवदेवो वततारमायया। वेनाङ्गजातस्य च पौरुषाणि ते वाचस्पतीनामपि बभ्रमुर्धियः। थाप्युदारश्रवसः पृथोर्हरेः कलावतारस्य कथामृता धृताः। यथोपदेशं मुनिभिः प्रचोदिताः श्लाघ्यानि कर्माणि वयं वितन्महे। एष धर्मभृतां श्रेष्ठो लोकं धर्मेऽनुवर्तयन्। गोप्ता च धर्मसेतोनां शास्ता तत्परिपन्थिनाम्। एष वै लोकपालानां बिभर्त्येकस्तनौ तनूः। काले काले यथा भागं लोकयोरुभयोर्हितम्। वसुकाल उपादत्ते काले चायं विमुञ्चति। समः सर्वेषु भूतेषु प्रतपन् सूर्यवद्विभुः। तितिक्षत्यक्रमं वैन्य उपर्याक्रमतामपि। भूतानां करुणः शश्वदार्तानां क्षितिवृत्तिमान्। देवे वर्षत्यसौ देवो नरदेववपुर्हरिः। कृच्छप्राणाः प्रजाह्येष रक्षिष्यत्यञ्जसेन्द्रवत्। आप्याययत्यसौ लोकं वदनामृतमूर्तिना। सानुरागावलोकेन विशदस्मितचारुणा। अव्यक्तवर्त्मैष विशुद्धकार्यो गम्भीरचेता उपगुप्तवित्तः। अनन्तमाहात्म्यगुणैकधामा पृथुः प्रचेता इव संवृतात्मा। दुरासदो दुर्विषः आसन्नोऽपि विदूरवत्। नैवाभिभवितुं शक्यो वेनारण्युत्थितो नलः। अन्तर्बहिश्च भूतानां पश्यन् कर्माणि चारणैः। उदासीन इवाध्यक्षो वायुरात्मेव देहिनाम्। नादण्ड्यन् दण्डयत्येष सुतमात्मद्विषामपि। दण्डयत्यात्मजमपि दण्ड्यन् धर्मपथे स्थितः। अस्या प्रतिहतं चक्रं पृथोरामानसाचलात्। वर्तते भगवानर्को यावत्तपति गोगणैः। रञ्जयिष्यति यल्लोकमयमात्मविचेष्टितैः। अथामुमाहूराजानं मनोरञ्जनकैः प्रजाः। दृढव्रतः सत्यसन्धो ब्रह्मण्यो वृद्धसेवकः। शरण्यः सर्वभूतानां मानदो दीनवत्सलः। मातृभक्तिः परस्त्रीषु पत्न्यामर्ध इवात्मनः। प्रजासु पितृवत्स्निग्धः किङ्करो ब्रह्मवादिनाम्। देहिनामात्मवत्प्रेष्ठः सुहृदानन्दवर्धनः। मुक्तसङ्गप्रसङ्गो यन्दण्डपाणिरसाधुषु। एष दोग्धा महीं वीरोगां सतीमोजसौषधीः। समां करिष्यते चेमान् धनुः कोट्या समन्ततः। अयं तु साक्षात् भगवांस्त्र्यधीशः कूटस्थ आत्मा कलयावतीर्णः। यस्मिन्न विद्यारचितं निरर्थकं पश्यन्ति नानात्वमिव प्रतीतम्। अयं भुवो मण्डलमोदयाद्रेर्गौप्तैकवीरो नरदेवनाथः। आस्थाय चैत्रं रथमात्तचापः पर्यस्यते दक्षिणतो यथार्कः। तस्मै नृपालाः किल तत्र तत्र बलिं हरिष्यन्ति स लोकपालाः। मंस्यन्त्यमीषां स्त्रिय आदिराजं चक्रायुधं तद्यश उच्चरन्त्यः। अयं महीङ्गान् दुदुहेऽधिराजः प्रजापतिर्वृत्तिकरः प्रजानाम्। यो लीलयाद्रीन् स्वशरासकोट्या भिन्दन् समाङ्गामकरोद्यथेन्द्रः। विस्फूर्जयन्नाजगवन्धनुस्वं यदाचरत्क्ष्मामविषह्य आजौ। तदा निलिल्युर्दिशि दिश्यसन्तो लाङ्गूलमुद्यम्य यथा मृगेन्द्रः। एषोऽश्वमेधाञ्छतमाजहार सरस्वती प्रादुरभूद्धि यत्र। अहार्षीद्यस्य हयं पुरन्दरः शतक्रतुश्चरमे वर्तमाने। एष स्वसद्मोपवने समेत्य सनत्कुमारं भगवन्तमेकम्। आराध्य भक्त्या लभतामलन्तज्ञानं यतो ब्रह्मपरं वदन्ति। तत्र तत्र गिरस्तास्ता इति विश्रुतविक्रमः।
श्रोष्यत्यात्माश्रिता गाथाः पृथुः पृथुपराक्रमः दिशो विजित्या प्रतिरुद्धचक्रस्वतेजसोत्पाटितलोकशल्यः एवं सुरेन्द्रैरुपगीयमानमहानुभावो भवितापतिर्भुवः मैत्रेय उवाच एवं स भगवान् वैन्यः ख्यापितो गुणकर्मभिः छन्दयामास तान् कामैः प्रतिपूज्याभिनन्द्य च ब्राह्मणप्रमुखान् वर्णान् भृत्यामात्यपुरोधसः पौराञ्जानपदान् श्रेणीः प्रकृतिः समपूजयत् विदुर उवाच कस्माद्दधारगोरूपं धरित्री बहुरूपिणी यान्दुदोह पृथुस्तत्र को वत्सो दोहनं च किम् प्रकृत्या विषमा देवी कृता तेन समा कथम् तस्य मेध्यं हयन् देवः कस्य हेतोरपाहरत् सनत्कुमाराद् भगवतो ब्रह्मन् ब्रह्मविदुत्तमात् लब्ध्वा ज्ञानं स विज्ञानं राजर्षिः काङ्गतिं गतः यच्चान्यदपि कृष्णस्य ब्रह्मन् भगवतः प्रभोः श्रवः सुश्रवसः पुण्यं पूर्वदेहकथाश्रयम् भक्ताय तव चाधोक्षजस्य च वक्तुमर्हसि यो दुह्यद्वैन्यरूपेण गामि माम् श्रीशुक उवाच चोदितो विदुरेणैवं वासुदेवकथां प्रति प्रशस्यतं प्रीतमना मैत्रेयः प्रत्यभाषत मैत्रेय उवाच यदाभिषिक्तः पृथुरङ्गविप्रैरामन्त्रितो जनतायाश्च पालः प्रजानिरन्ये क्षितिपृष्ठ एत्यक्षुत्क्षामदेहाः पतिमभ्यवोचन् प्रजा ऊचुः वयं राजञ्जाठरेणाभितप्ता यथाग्निना कोटरस्थेन वृक्षः त्वामद्य याताः शरणं शरण्यं यस्याधिनो वृत्तिकरः पतिर्नः तन्नो भवानर्हतिरातवेन्नं क्षुधार्दितानान्नरदेवदेव यावन्ननङ्क्ष्यामः उज्झितान्न वार्तापतिस्त्वं किल लोकपालः मैत्रेय उवाच पृथुः प्रजानां करुणं निशम्य परिवेदितं दीर्घं दध्यौ कुरुश्रेष्ठनिमित्तं सोऽन्वपद्यत पृथिव्यौषधिबीजानि निगीर्णान्यसति शास्तरी तदहं देहिनां वृत्तिमात्मयोगेन साधये इति व्यवसितो बुद्ध्या प्रगृहीतशरासनः सन्दधे विशिखं भूमौ क्रुद्धस्त्रिपुरः यथा प्रवेपमाना धरणी निशम्योदायुधं च तम् गौः सत्यपाद्रवद्भीता मृगीव मृगयोर्धृतम् तामेवान्वव्रजद्वैन्यः कुपितोऽत्यरुणे क्षणः शरन् धनुषि सन्धाय यत्र यत्र पलायति सा दिशो विदिशो देवी रोदसी चान्तरन्तयोः धावती तत्र तत्रैनं ददर्शानूद्यतायुधम् लोकेनाविन्दतत्राणं वैन्यान् मृत्योरिव प्रजाः त्रस्ता तदा निववृते हृदयेन विदूयता अवोचाथ महाभागं धर्मज्ञापन्नवत्सल त्राहि मामपि भूतानां पालनेव स्थितो भवान् सत्वं जिघांससे कस्माद्दीनामकृतकिल्बिषाम् अहनिष्यत्कथं योषान् धर्मज्ञ इति यो मतः प्रहरन्ति न वै स्त्रीषु कृतागस्वपि जन्तवः किमु तत्त्वद्विधा राजन् करुणादीनवत्सलाः मान्निहत्याजरान्नावं यत्र विश्वं प्रतिष्ठितम् आत्मानं च प्रजाश्चेमाः कथमम्भसि धास्यसि पृथुरुवाच वसुधे त्वां वधिष्यामि मच्छासनपराङ्मुखीं भागं बर्हिषि या वृङ्क्ते न तनोषि च नो वसु यवसञ्जग्ध्यनुदिनन्नैव दोग्ध्यौधसंपयः तस्यामेवं हि दुष्टायान् दण्डो नात्र न शस्यते
त्वं खल्वौषधिबीजानि प्राक् सृष्टानि स्वयंभुवा न मुञ्चस्यात्मरुद्धानि मामवज्ञाय मन्दधीः अमूषाङ्क्षुत्परीतानामार्तानां परिवेदितम् शमयिष्यामि तद्बाणैर्भिन्नायास्तव मेधसा पुमान् योषिदुतक्लीब आत्मसम्भावनोधमः भूतेषु निरनुक्रोशो नृपाणां तद्वधोवरः त्वां स्तब्धान् दुर्मदान् नीत्वा मायागान्तिलशः शरैः आत्मयोगबलेनेमा धारयिष्याम्यहं प्रजाः एवं मन्युमयीं मूर्तिं कृतान्तमिव बिभ्रतम् प्रणता प्राञ्जलिः प्राहमही सञ्जातवेपथुः धरण्युवाच नमः परस्मै पुरुषाय मायया विन्यस्तनानातनवे गुणात्मने नमः स्वरूपानुभवेन निर्धुतद्रव्यक्रियाकारकविभ्रमोर्मये येनाहमात्मीयतनुर्विनिर्मिता धात्रा यतोऽयं गुणसर्गसङ्ग्रहः स एव मां हन्तुमुदायुधस्वराडुपस्थितोऽन्यं शरणं कमाश्रये ययेतदादावसृजच्चराचरं समाययात्माश्रयया वितर्क्यया तयैव सोऽयं किल गोप्तुमुद्यतः कथन्नु मान् धर्मपरो जिघांसति नूनन्तवेषस्य समीहितं जनैः स्वमायया दुर्जयया कृतात्मभिः न लक्ष्यते यस्त्वकरोदकार यद्योनेक एकः परतः स ईश्वरः सर्गादियोऽस्यानुरुणद्धिशक्तिभिर्द्रव्यक्रियाकारकचेतनात्मभिः तस्मै समुन्नद्धविरुद्धशक्तये नमः परस्मै पुरुषाय वेधसे स वै भवानात्मविनिर्मितं जगद्भूतेन्द्रियान्तःकरणात्मकं विभो संस्थापयिष्यन्नजमारसातलादभ्युज्जहाराम्भस आदिसूकरः अपामुपस्थे मयिनाव्यवस्थिताः प्रजा भवानद्यरिरक्षिषुः किल स वीरमूर्तिः समभूद्धराधरो यो मां पयस्युग्रशरो जिघांसति नूनं जनैरीहितमीश्वराणामस्मद्विधैस्तद्गुणसर्गमायया न ज्ञायते मोहितचित्तवृत्तिभिस्तेभ्यो नमो वीरयशस्करेभ्यः मैत्रेय उवाच इत्थं पृथुमभिष्टूय रुषा प्रस्फुरिताधरम् पुनराहावनिर्भीता संस्तभ्यात्मानमात्मना सन्नियच्छ विभो मन्युं विबोधश्रावितं च मे सर्वतः सारमादत्ते यथा मधुकरो बुधः अस्मिल्लोकेऽथवा मुष्मिन्मुनिभिस्तत्त्वदर्शिभिः दृष्टा योगाः प्रयुक्ताश्च पुंसां श्रेयः प्रसिद्धये तानातिष्ठति यः सम्यगुपायान् पूर्वदर्शितान् अपरश्रद्धयोपेत उपायान् विन्दतेऽञ्जसा ताननादृत्य यो विद्वान् अर्थानारभते स्वयं तस्य व्यभिचरन्त्यर्थाः प्रारब्धाश्च पुनः पुनः पुरा सृष्टाश्चौषधयो ब्राह्मणाय विशाम्पते भुज्यमाना मया दृष्टा असद्भिरधृतव्रतैः अपालिता नादृतास्ता भवद्भिर्लोकपालकैः चोरीभूतेऽथ लोकेऽहं यज्ञार्थे ग्रसमौषधीः नूनन्तावीरुधः क्षीणा मयि कालेन भूयसा शास्त्रदृष्टेन योगेन भवानादातुमर्हति वत्सङ्कल्पय मे वीरयेनाहं वत्सला तव धोक्ष्ये क्षीरमयान् कामाननुरूपं च दोहनम् दोग्धारं च महाबाहो भूतानां भूतभावन अन्नमीप्सितमोजस्वद्भगवान् वाञ्छते यदि समाञ्च कुरु मां राजन् देववृष्टं यथापयः अपर्तावपि भद्रन्ते उपावर्तेत मां विभो इति प्रियहितं वाक्यं भुव आदाय भूपतिः तथा चकार सर्वत्र सारमाददते बुधाः वत्सङ्कृत्वा मनुं पाणावदुहत् सकलौषधीः
ततो परे यथा कामन् दुदुहुः पृथुभाविताम् ऋषयो दुदुहुर्देवीमिन्द्रियेष्वथ सत्तमाः वत्सं बृहस्पतिं कृत्वा पयश्छन्दोमयं शुचि कृत्वा वत्सं सुरगणा इन्द्रं सोममदूदुहन् हिरण्मयेन पात्रेण वीर्यमोजो बलं पयः दैतेया दानवा वत्सं प्रह्लादमसुरर्षभम् विधाय दुदुहुः क्षीरमयः पात्रे सुरासवम् गन्धर्वाप्सरसो धुक्षन् पात्रे पद्ममये पयः वत्सं विश्वावसुं कृत्वा गान्धर्वं मधुसौभगम् वत्सेन पितरोर्यम्णा कव्यं क्षीरमधुक्षत आमपात्रे महाभागः श्रद्धया श्राद्धदेवताः प्रकल्प्य वत्सं कपिलं सिद्धाः सङ्कल्पनामयीम् सिद्धिन्नभसि विद्यां च ये च विद्याधरादयः अन्ये च मायिनो मायामन्तर्धानगतात्मना मयं प्रकल्प्य वत्सत्वे दुदुहुर्धारणामयीम् यक्षरक्षांसि भूतानि पिशाचाः पिशिताशनाः भूतेश वत्सा दुदुहुः कपाले क्षतजासवम् तथा हयो दन्दशूकाः सर्पानागाश्च तक्षकम् वत्सं विधाय दुदुहुर्बिलपात्रे विषं पयः पशवो यवसं क्षीरं वत्सं कृत्वा च गोवृषम् अरण्यपात्रे चाधुक्षन् मृगेन्द्रेण च दंष्ट्रिणः क्रव्यादाः प्राणिनः क्रव्यन् दुदुहुः स्वकलेवरे सुपर्णवत्सा विहगाश्चरञ्चाचरमेव च वटवत्सा वनस्पतयः पृथग्रसमयं पयः गिरयो हिमवद्वत्सा नानाधातून् स्वसानुषु सर्वे स्वमुख्यवत्सेन स्वे स्वे पात्रे पृथक् पृथक् सर्वकामदुघां पृथ्वीं दुदुहुः पृथुभाविताम् एवं पृथ्वादयः पृथ्वीमदुहन् स्वन्नमात्मनः दोहवत्सादिभेदेन क्षीरभेदं कुरुद्वः ततो महीपतिः प्रीतः सर्वकामदुघां पुथुः दुहितृत्वे चकारे मां प्रेम्णा दुहितृवत्सलः चूर्णयन् स्वधनुः कोट्या गिरिकूटानि राजराट् भूमण्डलमिदं वैन्यः प्रायश्चक्रे समं विभुः अथास्मिन् भगवान् वैन्यः प्रजानां वृत्तिदः पिता निवासान् कल्पयाञ्चक्रे तत्र तत्र यथार्हतः ग्रामान् पुरः पत्तनानि दुर्गाणि विविधानि च घोषान् व्रजांश्च शिबिरान् नगरान् खेटखर्वटान् प्राक्पृथोरिह नैवैषा पुरग्रामादिकल्पना यथा सुखं वसन्ति स्म तत्र तत्राकुतो भयाः मैत्रेय उवाच अथादीक्षतराजर्षिर्हयमेधशते न सह ब्रह्मावर्ते मनोः क्षेत्रे यत्र प्राची सरस्वती तदभिप्रेत्य भगवान् कर्मातिशयमात्मनः शतक्रतुर्नममृषे पृथोर्यज्ञमहोत्सवम् यत्र यज्ञपतिः साक्षात् भगवान् हरिरीश्वरः अन्वाहूयत सर्वात्मा सर्वलोकगुरुः प्रभुः अन्वितौ ब्रह्मशर्वाभ्यां लोकपालैः सहानुगैः उपगीयमानो गन्धर्वैर्मुनिभिश्चाप्सरो गणैः सिद्धा विद्याधरा दैत्या दानवा गुह्यकादयः सुनन्दनन्दप्रमुखाः पार्षदप्रवरा हरेः कपिलो नारदो दत्तो योगेशाः सनकादयः तमन्वीयुर्भागवता ये च तत्सेवनोत्सुकाः यत्र धर्मदुघा भूमिः सर्वकामदुघा मही दोग्धिस्माभीप्सितानर्थान् यजमानस्य भारत ऊहुः सर्वरसान्नद्यः क्षीरदध्यन्न गोरसान् तरवो भूरिवर्ष्माणः प्रासूयन्तमधुच्युतः सिन्धवो रत्ननिकरान् गिरयोन्नं चतुर्विधम्
उपायनान्युपाजह्रुः सर्वे लोकाः सपालकाः इति चाधोक्षजेशस्य पृथोर्यज्ञमहोदयम् असूयन् भगवानिन्द्रः प्रतिघातमचीकरत् चरमेणाश्वमेधेन यजमाने यजुष्पतिम् वैन्ये यज्ञपशुं स्पर्धन्नपोवाहतिरोहितः तमत्रिर्भगवानैक्षत्वरमाणं विहाय सा आमुक्तमिव पाषण्डं यो धर्मे धर्मविभ्रमः अत्रिणा चोदितो हन्तुं पृथुपुत्रो महारथः अन्वधावत संक्रुद्धस्तिष्ठतिष्ठेति चाब्रवीत् तन्तादृशाकृतिं वीक्ष्य मेने धर्मशरीरिणम् जटिलं भस्मनाच्छन्नं तस्मै बाणं न मुञ्चति पापान्निवृत्तं वै भूयो हन्तवेत्तिरचोदयत् जहि यज्ञहनन्तातमहेन्द्रं विबुधाधिपम् एवं वैन्यसुतः प्रोक्तस्त्वरमाणं विहाय सा अन्वधावदति क्रुद्धो रावणं गृध्रराडिव सोऽश्वं रूपं च तद्धित्वा तस्थावन्तर्हितस्वराट् धीरस्वपशुमादाय पितुर्यज्ञमुपेयिवान् तत्तस्य चाद्भुतं कर्म विलक्ष्य परमर्षयः नामधेयं ददुस्तस्मै विजिताश्व इति प्रभो उपसृज्य तमस्तीव्रं जहाराश्वं पुनर्हरिः चशालयूपयोश्छन्नो हिरण्यरशनं विभुः अत्रिः सन्दर्शयामास त्वरमाणं विहाय सा कपालखट्वाङ्गधरं वीरो नैनमबोधत अत्रिणा चोदितस्तस्मै सन्दधे विशिखं रुषा सोऽश्वं रूपं च तद्धित्वा तस्थावन्तर्हितस्वराट् वीरश्चाश्वमुपादाय पितृयज्ञमथाव्रजत् तदवद्यं हरेरूपं जगृहुर्ज्ञानदुर्बलाः यानि रूपाणि जगृहे इन्द्रो हयजिहीर्षया तानि पापस्य खण्डानि लिङ्गं खण्डमिहोच्यते एवमिन्द्रे हरत्यश्वं वैन्ययज्ञजिघांसया तद्गृहीतविसृष्टेषु पाषण्डेषु मतिर्नृणाम् धर्म इत्युपधर्मेषु नग्नरक्तपटादिषु प्रायेण सज्जते भ्रान्त्यापेशलेषु च वाग्मिषु तदभिज्ञाय भगवान् पृथुः पृथुपराक्रमः इन्द्राय कुपितो बाणमादत्तोद्यतकार्मुकः तमृत्विजः शक्रवधाभिसन्धितं विचक्ष्य दुष्प्रेक्ष्यमसह्यरंहसा निवारयामासुरहो महामतेन युज्यतेऽत्रान्यवधो प्रचोदितः वयं मरुत्वन्तमिहार्थनाशनं ह्वयामहे त्वच्छ्रवसा हतत्विषम् अयातयामोपहवैस्तमग्नये प्रसह्य राजञ्जुहवामते हितम् इत्यामन्त्र्य क्रतुपतिं विदुरास्यर्त्विजोरुषा शृण्यस्तञ्जुह्वतोऽभ्येत्य स्वयंभूः प्रत्यषेधत न वध्यो भवतामिन्द्रो यद्यज्ञो भगवत्तनुः तञ्जिघांसत यज्ञेन यस्येष्टास्तनवः सुराः तदिदं पश्यत महद्धर्मव्यतिकरं द्विजाः इन्द्रेणानुष्ठितं राज्ञः कर्मैतद्धिजिघांसया पृथुकीर्तिः पृथो भूयास्त्वं ह्येको न शतक्रतुः अलन्ते क्रतुभिः शिष्टैर्यद्भवान् मोक्षधर्मवित् नैवात्मने महेन्द्राय रोषमाहर्तुमर्हसि उभावपि हि भद्रन्ते उत्तमश्लोकविग्रहौ मास्मिन् महाराजकृथा स्म चिन्तान्निशामयास्मद्वच आदृतात्मा यध्यायतो दैवहतन्तु कर्तुं मनोति कष्टं विशते तमोऽन्धम् क्रतुर्विरमतामेष देवेषु दुरवग्रहः धर्मव्यतिकरो यत्र पाषण्डैरिन्द्रनिर्मितैः येभिरिन्द्रोपसंसृष्टैः पाखण्डैर्हारिभिर्जनम् ह्रियमाणं विचक्ष्वैतद्यस्ते यज्ञधृगश्वमुट् भवान् परित्रातुमिहावतीर्णो धर्मं च नानासमयानुरूपम्
वेनापचारादवलुप्तमद्य तद्देहतो विष्णुकलासि वैन्य सत्वं विमृश्याभिभवं प्रजापतेः सङ्कल्पितं विश्वसृजोति पीप्रुहि ऐन्द्रीं च मायामुपधर्ममातरं प्रचण्डपाखण्डपथं प्रभो जहि मैत्रेय उवाच इत्थं स लोकगुरुणा समादिष्टो विशाम्पतिः तथा च कृतवान् सख्यं मघोनापि च सन्दधे कृतावभृत्य स्नानाय पृथवे भूरि कर्मणे वरान् ददुस्ते वरदा ये तद्बर्हिषि तर्पिताः विप्राः सत्याशिषस्तुष्टाः श्रद्धया लब्धदक्षिणाः आशिषो युजुः क्षत्तरादिराजाय सत्कृताः तथा हूता महाबाहो सर्व एव समागताः पूजिता दानमानाभ्यां पितृदेवर्षिमानवाः मैत्रेय उवाच भगवांश्चापि वैकुण्ठः साकं मघवता विभुः यज्ञैर्यज्ञपतिस्विष्टो यज्ञभुक्तमभाषत श्रीभगवानुवाच एष ते कार्षीद्भङ्गं हयमेधशतस्यः क्षमापयत आत्मानममुष्य क्षन्तुमर्हसि सुधियः साधवो लोके नरदेव नरोत्तमा नाभिद्रुह्यन्ति भूतेभ्यो यर्ह्यनात्मा कलेवरम् पुरुषा यदि मुह्यन्ति त्वादृशा देवमायया श्रम एव परञ्जातो दीर्घया वृद्धसेवया अत एव इमं विद्वान् विद्याकामकर्मभिः आरब्धमिति नैवास्मिन् प्रतिबुद्धोऽनुषज्जते असंसक्तः शरीरेऽस्मिन्नमुनोत्पादिते गृहे अपत्ये द्रविणे दारे कः कुर्यान्ममतां बुधः एकः शुद्धः स्वयं ज्योतिर्निर्गुणोऽसौ गुणाश्रयः सर्वगोनावृतः साक्षी निरात्मानात्मनः परः देहाद्यपार्थास्तद्धर्मा न स्युस्तद्द्रष्टुरात्मनः कैवल्यं तस्य वै धर्मः सुषुप्तं तन्निदर्शनम् य एवं सन्तमात्मानमात्मस्थं वेदपूरुषः नाज्यते प्रकृतिस्थोऽपि तद्गुणैः समवस्थितः यस्वधर्मेण मान्नित्यं निराशीः श्रद्धयान्वितः भजते शनकैस्तस्य मनो राजन् प्रसीदति परित्यक्तगुणः सम्यग्दर्शनो विशदाशयः शान्तिं मे समवस्थानं ब्रह्मकैवल्यमश्नुते उदासीनमिवाध्यक्षं द्रव्यज्ञानक्रियात्मनाम् कूटस्थमिममात्मानं यो वेदाप्नोति शोभनम् भिन्नस्य लिङ्गस्य गुणप्रवाहं द्रव्यक्रियाकारकचेतनात्मनः दृष्ट्वा सुसम्पत्सु विपत्सु सूरयो न विक्रियन्ते मयि बद्धसौहृदाः समः समानोत्तममध्यमाधमः सुखे च दुःखे च जितेन्द्रियाशयः मयोपक्लुप्ताखिलसत्त्वसंयुतो विधत्स्वधीराखिललोकरक्षणम् श्रेयः प्रजापालनमेव राज्ञो यत्साम्पराये सुकृतं षष्ठमंशम् अतोऽन्यथा हृतपुण्यः प्रजानामरक्षिता करहारोघमत्ति एवं द्विजाग्र्यानुमतानुवृत्तधर्मप्रधानान्यतमो वितास्याः ह्रस्वेन कालेन गृहोपयातान् द्रष्टासि सिद्धाननुरक्तलोकः वरं च मत्कञ्चन मानवेन्द्रवृणीष्वतेऽहं गुणशीलयन्त्रितः नाहं मखैर्वै सुलभस्तपोभिर्योगेन वा यः समरुत्तवर्ती मैत्रेय उवाच स इत्थं लोकगुरुणा विश्वक्सेनेन विश्वजित् अनुशासित आदेशं शिरसा जगृहे हरेः स्पृशन्तं पादयोः शीर्ष्णा व्रीडन्तं स्वेन कर्मणा शतक्रतुं परिष्वज्य विद्वेषं विससर्जः भगवानपि विश्वात्मा पृथुनोपहृतार्हणः समुज्जिहानया भक्त्या गृहीतचरणाम्बुजः प्रस्थानाभिमुखोऽप्येनमनुग्रहविलम्बितः
पश्यन् पद्मपलाशाक्षो न प्रतस्थे सुहृत्सताम् स आदिराजो रचिताञ्जर्हरिं विलोकितुन्नाशकदश्रुलोचनः न किञ्चनोवाच स बाष्पविक्लवो हृदोपगुह्यामुमथ व्यवस्थितः अथाभिमृज्याश्रुकणान् विलोकयन्न तृप्तदृग्गोचरमाह पूरुषम् पदास्पृशन्तं क्षितिमं स उन्नते विन्यस्तहस्ताग्रमुरङ्गविद्विषः पृथुरुवाच वरान् विभो त्वद्वरदेश्वराद्बुधः कथं वृणीते गुणविक्रियात्मनाम् येनारकाणामपि सन्ति चैहिकास्तानीशकैवल्यपतेर्वृणीतकः न कामयेनाथ तदप्यहं क्वचिन्न यत्र युष्मच्चरणाम्बुजासवम् महत्तमान्तरहृदयान्मुखच्युतं विधत्स्व कर्णामृतमेष मे वरः स उत्तमश्लोकमहन्मुखच्युतो भवत्पदाम्भोजसुधाकणानिलः स्मृतिं पुनर्विस्मृततत्त्ववर्त्मनां कुयोगिनान्नो वितरत्यलं वरैः यशः शिवं सुश्रव आर्यसङ्गमे यदृच्छया चोपशृणोति ते सकृत् कथं गुणज्ञो विरमेदृते पशुं शीर्यत्प्रवव्रे गुणसङ्ग्रहेच्छया अथा भजन्त्वाखिलपूरुषोत्तमं गुणालयं पद्मकरेवलालसः प्यावयोरेकपतिस्पृधोः कलिर्न स्यात् कृतस्त्वच्चरणैकतानयोः जन्तोर्जगत्यां जगदीश वैशसं स्यादेव यत्कर्मणि नः समीहितम् करोषि फल्ग्वप्युरुदीनवत्सलस्व एवधिष्ण्येभिरतस्य किन्तया भजन्त्यथ त्वामत एव साधवो व्युदस्तमाया गुणविभ्रमोदयम् भवत्पदानुस्मरणादृते सतान्निमित्तमन्यद्भगवन्न विद्महे मन्ये गिरन्ते जगतां विमोहिनीं वरं वृणीष्वेति भजन्तमात्थयत् वाचानुतन्त्या यदि ते जनोऽसितः कथं पुनः कर्म करोति मोहितः त्वन्माययाद्धा जगदीश खण्डितो यदन्यदाशास्तरुतात्मनो बुधः यथा चरेद्बालहितं पिता स्वयं तथा त्वमेवार्हसि नः समीहितम् श्रीभगवानुवाच साधुते वसितं राजन्नाशास्तेन यदाशिषः स्वर्गापवर्गनरकान् समं पश्यति मत्परः प्रीतो हन्ते महाराजरोषं दुस्त्यजमत्यजः श्रद्धधानो मदादेशं तन्मह्यं परमार्हणम् मैत्रेय उवाच इति वैन्यस्य राजर्षेः प्रतिनन्द्यार्थवद्वचः पूजितोऽनुगृहीत्वैनं गन्तुं चक्रेच्युतो मतिम् देवर्षिपितगन्धर्वसिद्धचारणपन्नगाः किन्नराप्सरसो मर्त्याः खगा भूतान्यनेकशः यज्ञेश्वरधिया राज्ञा वाग्वित्ताञ्जलिभक्तितः सभाजिता ययुः सर्वे वैकुण्ठानुगतास्ततः भगवानपि राजर्षेः सोपाध्यायस्य पश्यतः हरन्निव मनोमुष्य स्वधाम प्रत्यगात् प्रभुः अदृष्टाय नमस्कृत्य स्वस्य सन्दर्शितात्मने वासुदेवाय देवानां देवाय स्वपुरं ययौ मैत्रेय उवाच मौक्तिकैः कुसुमस्रग्भिर्दुकूलैः स्वर्णतोरणैः महासुरभिर्धूपैर्मण्डितं तत्र तत्र वै चन्दना गुरुतो यार्द्ररथ्या चत्वरमार्गवत् पुष्पाक्षतफलैस्तोयैर्लाजैरर्चिभिरर्चितम् संवृतैः कदलीस्तम्भैः पूगपोतैः परिष्कृतम् तरुपल्लवमालाभिः सर्वतः समलङ्कृतम् प्रजास्तन्दीपबलिभिः सम्भृताशेषमङ्गलैः अभीयुर्मृष्टकन्याश्च मृष्टकुण्डलमण्डिताः शङ्खदुन्दुभिघोषेण ब्रह्मघोषेण चर्त्विजाम् विवेशभवनं भूयस्तूयमानो गतस्मयः पूजितः पूजयामास तत्र तत्र महायशाः पौराञ्जानपदांस्तांस्तान् प्रीतः प्रियवरप्रदः
स एवमादीन्यनवद्यचेष्टितः कर्माणि भूयांसि महन्महत्तमः कुर्वन् शशासावनिमण्डलं यशस्फीतन्निधायारुरुहे परं पदम्। सूत उवाच श्रुत्वादिराजस्य यशो विजृम्भितं गुणैरशेषैर्गुणवत्सभाजितम् क्षत्ता महाभागवतः सदस्पते कौशारविं प्राह गुरुं समर्चयन्। विदुर उवाच सोऽभिषिक्तः पुथुर्विप्रैर्लब्धा शेषसुरार्हणः बिभ्रच्च वैष्णवन्तेजो बाह्वोर्याभ्यां दुदोहगाम् कोऽन्वस्य कीर्तिन्न शृणोत्यभिज्ञो यद्विक्रमोच्छिष्टमशेषभूपाः लोकाः सपाला उपजीवन्ति काममद्यापि तन्मे वद कर्मशुद्धम्। मैत्रेय उवाच गङ्गायमुनयोर्नद्योरन्तरा क्षेत्रमावसन् आरब्धानेव बुभुजे भोगान् पुण्यजिहासया सर्वत्रास्खलिता देशः सप्तद्वीपैकदण्डधृक् अन्यत्र ब्राह्मणकुलादन्यत्राच्युतगोत्रतः एकदासीन्महासत्रदीक्षा तत्र दिवौकसाम् समाजो ब्रह्मर्षीणां च देवर्षीणां च सत्तमा तस्मिन्नर्हत्सु सर्वेषु स्वर्चितेषु यथार्हतः उत्थितः ससदो मध्ये ताराणामुडुराडिव प्रांशुः पीनायतभुजो गौरः कञ्जारुणे क्षणः सुनासः सुमुखः सौम्यः पीनांसः सुद्विजस्मितः व्यूढवक्षा बृहच्छ्रोणिर्वलीवल्गुतरोदरः आवर्तनाभिरोजस्वी काञ्चनो रुरुदग्रवाक् सूक्ष्मवक्रासितस्निग्धमूर्धजः कम्बुकन्धरः महाधने दुकूलाग्र्ये परिधायोपधाय च व्यञ्जिताशेषगात्रश्रीर्नियमे न्यस्तभूषणः कृष्णाजिनधरः श्रीमान् कुशपाणिः कृतोचितः शिशिरस्निग्धताराक्षः तानैक्षतसमन्ततः ऊचिवानिदमुर्वीशः सदस्यान् हर्षयन्निव चारुचित्रपदं श्लक्ष्णं हृद्यङ्गूढमविक्लवम्। पृथुर्वाच सभ्याः शृणुत भद्रं वः साधवो य इहागताः सत्सु जिज्ञासुभिर्धर्ममावेद्यं स्वमनीषितम् अहं दण्डधरो धात्रा प्रजानामिह योजितः रक्षिता वृत्तिदस्तेषु सेतुषु स्थापिता पृथक् तस्य मे तदनुष्ठानाद्यदाहुर्ब्रह्मवादिनः लोकाः स्युः कामसन्दोहा यस्य तुष्यति दिष्टदृक् य उद्धरेत्करं राजा प्रजाधर्मेष्वशिक्षयन् प्रजानां शमलं भुङ्क्ते भागं च स्वं जहाति सः तत्प्रजा भर्तृपिण्डार्थं स्वार्थमप्यनसूयवः कुरुताधोक्षजधियन्तर्हि मेऽनुग्रहः कृतः यूयन्तदनुमोदध्वं पितृदेवर्षयो मलाः कर्तुः शास्तुरनुज्ञातुस्तुल्यं यत्प्रेत्य तत्फलम् अस्ति यज्ञपतिर्नाम केषाञ्चिदिह सत्तमाः इहामुत्र च लक्ष्यन्ते ज्योत्स्नावत्यः क्वचिद्भुवः मनोरुत्तानपादस्य ध्रुवस्यापि महीपतेः प्रियव्रतस्य राजर्षेरङ्गस्यास्मत्पितुः पितुः ईदृशानामथान्येषामजस्य च भवस्य च प्रह्लादस्य बलेश्चापि कृत्यमस्ति गदाभृतः राज्यस्वर्गापवर्गाणां प्रायेणैकात्महेतुता दौहित्रादीनृते मृत्योः शोच्यान् धर्मविमोहितान् यत्पादसेवाभिरुचिस्तपस्विनामशेषजन्मोपचितं मलन्धियः सद्यः क्षिणोत्यन्वहमेधती सती यथा पदाङ्गुष्ठविनिसृता सरेत् विनिर्धुताशेषमनोमलः पुमानसङ्गविज्ञानविशेषवीर्यवान् यदङ्घ्रिमूले कृतकेतनः पुनर्न संसृतिं क्लेशवहां प्रपद्यते
तमेव यूयं भजतात्मवृत्तिभिर्मनोवचः कायगुणैः स्वकर्मभिः अमायिनः कामदुघाङ्घ्रिपङ्कजं यथाधिकारावसितार्थसिद्धये असाविहानेकगुणाध्वरैः सता पृथग्विधैर्द्रव्यगुणक्रियोक्तिभिः सम्पद्यतेऽर्थाशयलिङ्गनामभिर्विशुद्धविज्ञानघनस्वरूपतः प्रधानकालाशयकर्मसङ्ग्रहः शरीरशेषं प्रतिपद्य चेतनः क्रियाफलत्वेन विभुर्विभाव्यते यथा नलो दारुषु तद्गुणात्मकः अहो बतामी वितरन्त्यनुग्रहं हरिं गुरुं यज्ञभुजामधीश्वरम् स्वधर्मयोगेन यजन्ति मामका निरन्तरं क्षोणितले धृतव्रताः मा जातु तेजः प्रभवेन्महर्द्धिभिस्तितिक्षया तपसा विद्यया च देदीप्यमाने जितदेवतानां कुले स्वयं राजकुले द्विजानाम् ब्रह्मण्यदेवः पुरुषः पुरातनो नित्यं हरिर्यच्चरणाभिवन्दनात् अवापलक्ष्मीमनपायिनीं यशो जगत्पवित्रं च महत्तमाग्रणीः यत्सेवया शेषगुणाश्रयस्वराट् विप्रप्रियस्तुष्यति काममीश्वरः तदेव तद्धर्मपरैर्विनीतैः सर्वात्मना ब्रह्मकुलन्निषेव्यताम् पुमाल्लभेताप्यतिवेलमात्मनः प्रसादतोऽत्यन्तशमं स्वतः स्वयम् यन्नित्यसम्बन्धनिषेवया ततः परं किमत्रास्ति सुखं हविर्भुजाम् अश्नात्यनन्तः खलु तत्त्वकोविदैः श्रद्धाहुतं यन्मुख ईड्यनामभिः न वै तथा चेतनया बहिष्कृते हुताशने पारमहंस्यवर्यगुः यद्ब्रह्म नित्यं विरजं सनातनं श्रद्धातपो मङ्गलमौनसंयमैः समाधिना बिभ्रदिहार्थसिद्धये यत्रेदमादर्श इवावभासते तेषामहं पादसरोजरेणुमार्यावहेयाधिकिरीट आयुः यन्नित्यदा बिभ्रत आशुपापन्नश्यत्यमुं सर्वगुणा भजन्ति गुणालयं शीलधनं कृतज्ञं श्रद्धाश्रयं संवृणतेऽनुसम्पदः प्रसीदतां ब्रह्मकुलङ्गवाञ्च जनार्दनः सानुचरश्च मह्यम् मैत्रेय उवाच इति ब्रुवाणन् नृपतिं पितृदेवद्विजातयः तुष्टुवुर्हृष्टमनसः साधुवादेन साधवः पुत्रेण जयते लोकानिति सत्यवती श्रुतिः ब्रह्मदण्डहतः पापो यद्वेनोत्यतरत्तमः हिरण्यकशिपुश्चापि भगवन्निन्दया तमः विविक्षुरत्यगात् सूनोः प्रह्लादस्यानुभावतः वीरवर्यपितः पृथ्व्याः समः सञ्जीवशाश्वतीः यस्येदृश्यच्युते भक्तिः सर्वलोकैकभर्तरी अहो वयं ह्यद्यपवित्रकीर्ते त्वयैव नाथेन मुकुन्दनाथाः यदुत्तमश्लोकतमस्य विष्णोर्ब्रह्मण्यदेवस्य कथां व्यनक्षि नात्यन्तिकमिदन्नाथ तव जीव्यानुशासनम् प्रजानुरागो महतां प्रकृतिः करुणात्मनाम् अद्य नस्तमसः पारस्त्वयोपासादितः प्रभो भ्राम्यतान्नष्टदृष्टीनां कर्मभिर्दैवसंज्ञितैः नमो विवृद्धसत्त्वाय पुरुषाय महीयसे यो ब्रह्मक्षत्रमाविश्य बिभर्तीदं स्वतेजसा